ॐ श्री गणेशाय नमः। अथ श्री हनुमत्स्तवराजः विनियोगः। अस्य श्री हनुमत्स्तवराज स्तोत्रमन्त्रस्य वसिष्ठ भगवान् ऋषिः अनुष्टुप् छन्दः। श्री हनुमान देवता ह्रां बीजां ह्रीं शक्तिः ह्रौं कीलकां मम श्री हनुमत् प्रसाद सिद्ध्यर्थे पाठे विनियोगः। ध्यानाम् उद्यन्मार्ताण्डकोटिप्रकटरुचिकरं चारुवीरासनस्थं मौञ्जीयज्ञोपवीताभरणमुरशिखा शोभितां कुण्डलाङ्गं भक्तानामीष्टिदं तं प्रणुत मुनिजनं वेदनात् प्रमोदं ध्यायेद्देवं विधेयं पलवककुलपतिं गोष्पदीभूतवार्धिम्। श्री हनुमान महावीरो वीरभद्रवरोत्तमः वीरः शक्तिमतां श्रेष्ठो वीरेश्वरवरप्रदः यशस्करः प्रतापाढ्यो सर्वमङ्गलसिद्धिदः सानन्दमूर्तिर्गहनो गम्भीरः सुरपूजितः दिव्यकुण्डलभूषाय दिव्यालङ्कारशोभिने पीताम्बरधरप्राज्ञा नमस्ते ब्रह्मचारिणे कौपीनवसनाक्रान्ता दिव्ययज्ञोपवीतिने कुमाराय प्रसन्नाय नमस्ते मौञ्जीधारिणे सुभद्रशुभदाता च शुभगो रामसेवकः यशप्रदो महातेजा बलाढ्यो वायुनन्दनः जितेन्द्रियो महाबाहुर्वज्रदेहो नखायुधः सुराध्यक्षो महाधूर्यः पावनः पवनात्मजः वन्दमोक्षकरः शीघ्रः पर्वतोत्पाटनस्तथा दारिद्र्यभञ्जनः श्रेष्ठः सुखभोगप्रदायकः वायुजातो महातेजा सूर्यकोटिसमप्रभः सुप्रभादीप्तमद्भुता दिव्यतेजस्विने नमः अभयङ्करमुद्राय अवमृत्युविनाशिने संग्रामे जयदात्रे च अभिघ्नाय नमो नमः तत्त्वज्ञानामृतानन्द ब्रह्मज्ञो ज्ञानपारगः मेघनादप्रमोहाय हनुमद्ब्रह्मणे नमः रुच्चाड्यदीप्तबालार्क दिव्यरूपसुशोभितः प्रसन्नवदनश्रेष्ठा हनुमन्ते नमो नमः दुष्टग्रहविनाशश्च दैत्यदानवभञ्जनः साकन्यादिभूतहन्त्री नमोऽस्तु श्रीहनुमते महाधैर्य महाशौर्य महावीर महाबल अमेय विक्रमायैव हनुमन् वै नमोऽस्तु ते दशग्रीवकृतान्ताय रक्षः कुलविनाशिने ब्रह्मचर्यव्रतस्थाय महावीराय ते नमः भैरवाय महोग्राय भीमविक्रमणाय च सर्वज्वरविनाशाय कालरूपाय ते नमः सुभद्रदसुवर्णाङ्ग सुमङ्गलशुभङ्कर महाविक्रमसत्त्वाढ्य दिङ्मण्डलसुशोभिता पवित्राय कपीन्द्राय नमस्ते पापहारिणे सुविद्यरामदूताय कपिवीराय ते नमः तेजस्वी शत्रुहा वीरः वायुजः समप्रभावनः सुन्दरो बलवान् शान्तः आञ्जनेय नमोऽस्तु ते रमानन्द जयकर जानकी स्वासद प्रभो विष्णु भक्त महाप्राज्ञ
पिङ्गाक्ष विजयप्रदा राज्यप्रदः सुमाङ्गल्यः सुभगो बुद्धिवर्धनः सर्वसम्पत्तिदात्रे च दिव्यतेजस्विने नमः कल्याणकीर्तये जयमङ्गलाय जगत्तृतीयं धवलीकृताय तेजस्विने दीप्तदिवाकराय नमोऽस्तु दीप्ताय हरिष्वाय महाप्रतापाय विवर्धनाय मनोजवायाद्भुतवर्धनाय प्रौढप्रतापारुणलोचनाय नमोऽञ्जनानन्दकपीश्वराय कालाग्निदैत्यसंहर्ता सर्वशत्रुविनाशनः अचलोद्धारकश्चैव सर्वमङ्गलकीर्तिदः बलोत्कटो महाभीमः भैरवो मितविक्रमः तेजोनिधिः कविश्रेष्ठः सर्वारिष्टार्तिदुःखः उदतिक्रमणश्चैव लङ्कापुरविदाहकः सुभुजो द्विभुजो रुद्रः पूर्णप्रज्ञो नीलात्मजः राजवश्यकरश्चैव जनवश्यं तथैव च सर्ववश्यं स्वभावश्यं नमस्ते मारुतात्मजा महापराक्रमक्रान्तः यक्षराक्षसमर्दनः सौमित्री प्राणदात्रा च सीताशोकविनाशनः रक्षोघ्नो जनाशूनुश्च केसरी प्रियनन्दनः सर्वार्थदायको वीरः मल्लवैरी विनाशनः सुमुखाय सुरेशाय सुभदाय शुभात्मने प्रभावाय शुभावाय नमस्ते मिततेजसे वायुजो वायुपुत्रस्य कपीन्द्रः पवनात्मजः वीरश्रेष्ठा महावीर शिवभद्र नमोऽस्तु ते भक्तप्रियाय वीराय वीरभद्राय ते नमः स्वभक्तजनपालाय भक्त्योद्यानविहारिणे दिव्यमालाशुभूषाय दिव्यगन्धानुलेपने सुप्रसन्नप्रसन्नाय सर्वसिद्धिप्रदो भव वातात्मजमिदं स्तोत्रं पवित्रं यः पठेन्नरः अचलां श्रियमाप्नोति पुत्रपौत्रादिवृद्धिदां धनधान्यासमृद्धिं च आरोग्यं पुष्टिवर्धनम् वन्धमोक्षकरं शीघ्रं लभते वाञ्छितं फलम् राज्यदं राजसम्मानं संग्रामे जयवर्धनम् सुप्रसन्नो हनुमान् मे यशः श्रीजयकारकः श्रीहनुमान् महावीरो वीरभद्रवरोत्तमः वीरः शक्तिमतां श्रेष्ठो वीरेश्वरवरप्रदः यशस्करः प्रतापाढ्यो सर्वमङ्गलसिद्धिदः सानन्दमूर्तिर्गहनो गम्भीरः सुरपूजितः दिव्यकुण्डलभूषाय दिव्यालङ्कारशोभिने पीताम्बरधरप्राज्ञा नमस्ते ब्रह्मचारिणे कौपीनवसनाक्रान्ता दिव्ययज्ञोपवीतिने कुमाराय प्रसन्नाय नमस्ते मौञ्जीधारिणे सुभद्रशुभदाता च सुभगो रामसेवकः यशप्रदो महातेजा बलाढ्यो वायुनन्दनः जितेन्द्रियो महाबाहुर्वज्रदेहो नखायुधः सुराध्यक्षो महाधूर्यः पावनः पवनात्मजः वन्दमोक्षकरः शीघ्रः पर्वतोत्पाटनस्तथा दारिद्र्यभञ्जनः श्रेष्ठः सुखभोगप्रदायकः वायुजातो महातेजा सूर्यकोटिसमप्रभः सुप्रभादीप्तमद्भुता दिव्यतेजस्विने नमः अभयङ्करमुद्राय
अपमृत्युविनाशिने संग्रामे जयदात्रे च अभिघ्नाय नमो नमः तत्त्वज्ञानामृतानन्द ब्रह्मज्ञो ज्ञानपारगः मेघनादप्रमोहाय हनुमद्ब्रह्मणे नमः रुच्चाड्यदीप्तबालार्क दिव्यरूपसुशोभितः प्रसन्नवदनश्रेष्ठ हनुमन्ते नमो नमः दुष्टग्रहविनाशश्च दैत्यदानवभञ्जनः साकन्यादिभूतहन्त्री नमोऽस्तु श्रीहनुमते महाधैर्य महाशौर्य महावीर महाबल अमेय विक्रमायैव हनुमन् वै नमोऽस्तु ते दशग्रीवकृतान्ताय रक्षः कुलविनाशिने ब्रह्मचर्यव्रतस्थाय महावीराय ते नमः भैरवाय महोग्राय भीमविक्रमणाय च सर्वज्वरविनाशाय कालरूपाय ते नमः सुभद्रदसुवर्णांग सुमङ्गलशुभङ्कर महाविक्रमसत्त्वाढ्य दिङ्मण्डलसुशोभिता पवित्राय कपीन्द्राय नमस्ते पापहारिणे सुविद्यरामदूताय कपिवीराय ते नमः तेजस्वी शत्रुहा वीरः वायुजः समप्रभावनः सुन्दरो बलवान् शान्तः आञ्जनेय नमोऽस्तु ते रमानन्दजयकर जानकी स्वासद प्रभो विष्णुभक्तमहाप्राज्ञ पिङ्गाक्ष विजयप्रदा राज्यप्रदः सुमाङ्गल्यः सुभगो बुद्धिवर्धनः सर्वसम्पत्तिदात्रे च दिव्यतेजस्विने नमः कल्याणकीर्तये जयमङ्गलाय जगत्तृतीयं धवलीकृताय तेजस्विने दीप्तदिवाकराय नमोऽस्तु दीप्ताय हरिश्वाय महाप्रतापाय विवर्धनाय मनोजवायाद्भुतवर्धनाय प्रौढप्रतापारुणलोचनाय नमोऽञ्जनानन्दकपीश्वराय कालाग्निदैत्यसंहर्ता सर्वशत्रुविनाशनः अचलोद्धारकश्चैव सर्वमङ्गलकीर्तिदः बलोत्कटो महाभीमः भैरवो मितविक्रमः तेजोनिधिः कविश्रेष्ठः सर्वारिष्टार्तिदुःखः उदधिक्रमणश्चैव लङ्कापुरविदाहकः सुभुजो द्विभुजो रुद्रः पूर्णप्रज्ञो नीलात्मजः राजवश्यकरश्चैव जनवश्यं तथैव च सर्ववश्यं स्वभावश्यं नमस्ते मारुतात्मजा महापराक्रमक्रान्तः यक्षराक्षसमर्दनः सौमित्री प्राणदात्रा च सीताशोकविनाशनः रक्षोघ्नो जनाशूनुश्च केसरी प्रियनन्दनः सर्वार्थदायको वीरः मल्लवैरीविनाशनः सुमुखाय सुरेशाय शुभदाय शुभात्मने प्रभावाय शुभावाय नमस्ते मिततेजसे वायुजो वायुपुत्रस्य कपीन्द्रः पवनात्मजः वीरश्रेष्ठा महावीर शिवभद्र नमोऽस्तु ते भक्तप्रियाय वीराय वीरभद्राय ते नमः स्वभक्तजनपालाय भक्त्योद्यानविहारिणे दिव्यमालाशुभूषाय दिव्यगन्धानुलेपने सुप्रसन्नप्रसन्नाय सर्वसिद्धिप्रदो भव वातात्मजमिदं स्तोत्रं पवित्रं यः पठेन्नरः अचलां श्रियमाप्नोति
पुत्रपौत्रादिवृद्धिदां धनधान्यासमृद्धिं च आरोग्यं पुष्टिवर्धनं बन्धमोक्षकरं शीघ्रं लभते वाञ्छितं फलं राज्यदं राजसम्मानं संग्रामे जयवर्धनं सुप्रसन्नो हनुमान् मे यशः श्रीजयकारकः श्री हनुमान् महावीरो वीरभद्रवरोत्तमः वीरः शक्तिमतां श्रेष्ठो वीरेश्वरवरप्रदः यशस्करः प्रतापाढ्यो सर्वमङ्गलसिद्धिदः सानन्दमूर्तिर्गहनो गम्भीरः सुरपूजितः दिव्यकुण्डलभूषाय दिव्यालङ्कारशोभिने पीताम्बरधरप्राज्ञा नमस्ते ब्रह्मचारिणे कौपीनवसनाक्रान्ता दिव्ययज्ञोपवीतिने कुमाराय प्रसन्नाय नमस्ते मौञ्जीधारिणे सुभद्रशुभदाता च शुभगो रामसेवकः यशप्रदो महातेजा बलाढ्यो वायुनन्दनः जितेन्द्रियो महाबाहुर्वज्रदेहो नखायुधः सुराध्यक्षो महाधूर्यः पावनः पवनात्मजः वन्दमोक्षकरः शीघ्रः पर्वतोत्पाटनस्तथा दारिद्र्यभञ्जनः श्रेष्ठः सुखभोगप्रदायकः वायुजातो महातेजा सूर्यकोटिसमप्रभः सुप्रभादीप्तमद्भुता दिव्यतेजस्विने नमः अभयङ्करमुद्राय अवमृत्युविनाशिने संग्रामे जयदात्रे च अभिघ्नाय नमो नमः तत्त्वज्ञानामृतानन्द ब्रह्मज्ञो ज्ञानपारगः मेघनादप्रमोहाय हनुमद्ब्रह्मणे नमः रुच्चाड्यदीप्तबालार्क दिव्यरूपसुशोभितः प्रसन्नवदनश्रेष्ठा हनुमन्ते नमो नमः दुष्टग्रहविनाशश्च दैत्यदानवभञ्जनः साकन्यादिभूतहन्त्री नमोऽस्तु श्रीहनोमते महाधैर्य महाशौर्य महावीर महाबल अमेय विक्रमायैव हनुमन् वै नमोऽस्तु ते दशग्रीवकृतान्ताय रक्षः कुलविनाशिने ब्रह्मचर्यव्रतस्थाय महावीराय ते नमः भैरवाय महोग्राय भीमविक्रमणाय च सर्वज्वरविनाशाय कालरूपाय ते नमः सुभद्रदसुवर्णांग सुमङ्गलशुभङ्कर महाविक्रमसत्त्वाढ्य दिङ्मण्डलसुशोभिता पवित्राय कपीन्द्राय नमस्ते पापहारिणे सुविद्यरामदूताय कपिवीराय ते नमः तेजस्वी शत्रुहावीरः वायुजः समप्रभावनः सुन्दरो बलवान् शान्तः आञ्जनेय नमोऽस्तु ते रमानन्दजयकर जानकी स्वासद प्रभो विष्णुभक्तमहाप्राज्ञा पिङ्गाक्ष विजयप्रदा राज्यप्रदः सुमाङ्गल्यः सुभगो बुद्धिवर्धनः सर्वसम्पत्तिदात्रे च दिव्यतेजस्विने नमः कल्याणकीर्तये जयमङ्गलाय जगत्तृतीयं धवलीकृताय तेजस्विने दीप्तदिवाकराय नमोऽस्तु दीप्ताय हरिश्वाय महाप्रतापाय विवर्धनाय मनोजवायाद्भुतवर्धनाय प्रौढप्रतापारुणलोचनाय नमोऽञ्जनानन्दकपीश्वराय कालाग्निदैत्यसंहर्ता
सर्वशत्रुविनाशनः अचलोद्धारकश्चैव सर्वमङ्गलकीर्तिदः बलोत्कटो महाभीमः भैरवो मितविक्रमः तेजोनिधिः कविश्रेष्ठः सर्वारिष्टार्तिदुःखः उदतिक्रमणश्चैव लङ्कापुरविदाहकः सुभुजो द्विभुजो रुद्रः पूर्णप्रज्ञो नीलात्मजः राजवश्यकरश्चैव जनवश्यं तथैव च सर्ववश्यं सभावश्यं नमस्ते मारुतात्मजा महापराक्रमक्रान्तः यक्षराक्षसमर्दनः सौमित्री प्राणदात्रा च सीताशोकविनाशनः रक्षोघ्नो जनाशूनुश्च केसरी प्रियनन्दनः सर्वार्थदायको वीरः मल्लवैरीविनाशनः सुमुखाय सुरेशाय सुभदाय शुभात्मने प्रभावाय सुभावाय नमस्ते मिततेजसे वायुजो वायुपुत्रस्य कपीन्द्रः पवनात्मजः वीरश्रेष्ठा महावीर शिवभद्र नमोऽस्तु ते भक्तप्रियाय वीराय वीरभद्राय ते नमः स्वभक्तजनपालाय भक्त्योद्यानविहारिणे दिव्यमालाशुभूषाय दिव्यगन्धानुलेपने सुप्रसन्नप्रसन्नाय सर्वसिद्धिप्रदो भव वातात्मजमिदं स्तोत्रं पवित्रं यः पठेन्नरः अचलां श्रियमाप्नोति पुत्रपौत्रादिवृद्धिदां धन्यधान्यासमृद्धिं च आरोग्यं पुष्टिवर्धनं वन्धमोक्षकरं शीघ्रं लभते वाञ्छितं फलं राज्यदं राजसम्मानं संग्रामे जयवर्धनं सुप्रसन्नो हनुमान् मे यशः श्रीजयकारकः श्रीहनुमान् महावीरो वीरभद्रवरोत्तमः वीरः शक्तिमतां श्रेष्ठो वीरेश्वरवरप्रदः यशस्करः प्रतापाढ्यो सर्वमङ्गलसिद्धिदः सानन्दमूर्तिर्गहनो गम्भीरः सुरपूजितः दिव्यकुण्डलभूषाय दिव्यालङ्कारशोभिने पीताम्बरधरप्राज्ञा नमस्ते ब्रह्मचारिणे कौपीनवसनाक्रान्ता दिव्ययज्ञोपवीतिने कुमाराय प्रसन्नाय नमस्ते मौञ्जीधारिणे सुभद्रशुभदाता च शुभगो रामसेवकः यशप्रदो महातेजा बलाढ्यो वायुनन्दनः जितेन्द्रियो महाबाहुर्वज्रदेहो नखायुधः सुराध्यक्षो महाधूर्यः पावनः पवनात्मजः वन्दमोक्षकरः शीघ्रः पर्वतोत्पाटनस्तथा दारिद्र्यभञ्जनः श्रेष्ठः सुखभोगप्रदायकः वायुजातो महातेजा सूर्यकोटिसमप्रभः सुप्रभादीप्तमद्भुता दिव्यतेजस्विने नमः अभयङ्करमुद्राय अवमृत्युविनाशिने संग्रामे जयदात्रे च अभिघ्नाय नमो नमः तत्त्वज्ञानामृतानन्द ब्रह्मज्ञो ज्ञानपारगः मेघनादप्रमोहाय हनुमद्ब्रह्मणे नमः रुच्चाड्यदीप्तबालार्क दिव्यरूपसुशोभितः प्रसन्नवदनश्रेष्ठः हनुमन्ते नमो नमः दुष्टग्रहविनाशश्च दैत्यदानवभञ्जनः साकन्यादिभूतहन्त्री नमोऽस्तु श्रीहनुमते महाधैर्य महाशौर्य
महावीर महाबल अमेय विक्रमायैव हनुमन् वै नमोऽस्तु ते। दशग्रीवकृतान्ताय रक्षः कुलविनाशिने ब्रह्मचर्यव्रतस्थाय महावीराय ते नमः। भैरवाय महोग्राय भीमविक्रमणाय च सर्वज्वरविनाशाय कालरूपाय ते नमः। सुभद्रदसुवर्णांग सुमङ्गलशुभङ्कर महाविक्रमसत्त्वाढ्य दिङ्मण्डलसुशोभिता पवित्राय कपीन्द्राय नमस्ते पापहारिणे। सुविद्यरामदूताय कपिवीराय ते नमः। तेजस्वी शत्रुहा वीरः वायुजः समप्रभावनः सुन्दरो बलवान् शान्तः आञ्जनेय नमोऽस्तु ते। रमानन्द जयकर जानकी स्वासद प्रभो विष्णु भक्त महाप्राज्ञ पिङ्गाक्ष विजयप्रदा राज्यप्रदः सुमाङ्गल्यः सुभगो बुद्धिवर्धनः सर्वसम्पत्तिदात्रे च दिव्यतेजस्विने नमः। कल्याणकीर्तये जयमङ्गलाय जगत्तृतीयं धवलीकृताय तेजस्विने दीप्तदिवाकराय नमोऽस्तु दीप्ताय हरिश्वाय महाप्रतापाय विवर्धनाय मनोजवायाद्भुतवर्धनाय प्रौढप्रतापारुणलोचनाय नमोऽञ्जनानन्दकपीश्वराय कालाग्निदैत्यसंहर्ता सर्वशत्रुविनाशनः अचलोद्धारकश्चैव सर्वमङ्गलकीर्तिदः बलोत्कटो महाभीमः भैरवो मितविक्रमः तेजोनिधिः कविश्रेष्ठः सर्वारिष्टार्तिदुःखः उदधिक्रमणश्चैव लङ्कापुरविदाहकः सुभुजो द्विभुजो रुद्रः पूर्णप्रज्ञो नीलात्मजः राजवश्यकरश्चैव जनवश्यं तथैव च सर्ववश्यं स्वभावश्यं नमस्ते मारुतात्मजा महापराक्रमक्रान्तः यक्षराक्षसमर्दनः सौमित्री प्राणदात्रा च सीताशोकविनाशनः रक्षोघ्नो जनाशूनुश्च केसरी प्रियनन्दनः सर्वार्थदायको वीरः मल्लवैरी विनाशनः सुमुखाय सुरेशाय सुभदाय शुभात्मने प्रभावाय सुभावाय नमस्ते मिततेजसे वायुजो वायुपुत्रस्य कपीन्द्रः पवनात्मजः वीरश्रेष्ठा महावीर शिवभद्र नमोऽस्तु ते भक्तप्रियाय वीराय वीरभद्राय ते नमः स्वभक्तजनपालाय भक्त्योद्यानविहारिणे दिव्यमालाशुभूषाय दिव्यगन्धानुलेपने सुप्रसन्नप्रसन्नाय सर्वसिद्धिप्रदो भव वातात्मजमिदं स्तोत्रं पवित्रं यः पठेन्नरः अचलां श्रियमाप्नोति पुत्रपौत्रादिवृद्धिदां धनधान्यासमृद्धिं च आरोग्यं पुष्टिवर्धनम् वन्धमोक्षकरं शीघ्रं लभते वाञ्छितं फलम् राज्यदं राजसम्मानं संग्रामे जयवर्धनम् सुप्रसन्नो हनुमान् मे यशः श्रीजयकारकः श्री हनुमान् महावीरो वीरभद्रवरोत्तमः वीरः शक्तिमतां श्रेष्ठो वीरेश्वरवरप्रदः यशस्करः प्रतापाढ्यो सर्वमङ्गलसिद्धिदः सानन्दमूर्तिर्गहनो
गम्भीरसुरपूजितः दिव्यकुण्डलभूषाय दिव्यालङ्कारशोभिने पीताम्बरधरप्राज्ञ नमस्ते ब्रह्मचारिणे कौपीनवसनाक्रान्ता दिव्ययज्ञोपवीतिने कुमाराय प्रसन्नाय नमस्ते मौञ्जीधारिणे सुभद्रशुभदाता च शुभगो रामसेवकः यशप्रदो महातेजा बलाढ्यो वायुनन्दनः जितेन्द्रियो महाबाहुर्वज्रदेहो नखायुधः सुराध्यक्षो महाधूर्यः पावनः पवनात्मजः वन्दमोक्षकरः शीघ्रः पर्वतोत्पाटनस्तथा दारिद्र्यभञ्जनः श्रेष्ठः सुखभोगप्रदायकः वायुजातो महातेजा सूर्यकोटिसमप्रभः सुप्रभादीप्तमद्भुता दिव्यतेजस्विने नमः अभयङ्करमुद्राय अवमृत्युविनाशिने सङ्ग्रामे जयदात्रे च अभिघ्नाय नमो नमः तत्त्वज्ञानामृतानन्द ब्रह्मज्ञो ज्ञानपारगः मेघनादप्रमोहाय हनुमद्ब्रह्मणे नमः रुच्याड्यदीप्तबालार्क दिव्यरूपसुशोभितः प्रसन्नवदनश्रेष्ठा हनुमन्ते नमो नमः दुष्टग्रहविनाशश्च दैत्यदानवभञ्जनः साकन्यादिभूतहन्त्री नमोऽस्तु श्रीहनुमते महाधैर्य महाशौर्य महावीर महाबल अमेय विक्रमायैव हनुमन् वै नमोऽस्तु ते दशग्रीवकृतान्ताय रक्षः कुलविनाशिने ब्रह्मचर्यव्रतस्थाय महावीराय ते नमः भैरवाय महोग्राय भीमविक्रमणाय च सर्वज्वरविनाशाय कालरूपाय ते नमः सुभद्रदसुवर्णाङ्ग सुमङ्गलशुभङ्कर महाविक्रमसत्त्वाढ्य दिङ्मण्डलसुशोभिता पवित्राय कपीन्द्राय नमस्ते पापहारिणे सुविद्यरामदूताय कपिवीराय ते नमः तेजस्वी शत्रुहा वीरः वायुजः समप्रभावनः सुन्दरो बलवान् शान्तः आञ्जनेय नमोऽस्तु ते रमानन्दजयकर जानकी स्वासद प्रभो विष्णुभक्तमहाप्राज्ञ पिङ्गाक्ष विजयप्रदा राज्यप्रदः सुमाङ्गल्यः सुभगो बुद्धिवर्धनः सर्वसम्पत्तिदात्रे च दिव्यतेजस्विने नमः कल्याणकीर्तये जयमङ्गलाय जगत्तृतीयं धवलीकृताय तेजस्विने दीप्तदिवाकराय नमोऽस्तु दीप्ताय हरिश्वाय महाप्रतापाय विवर्धनाय मनोजवायाद्भुतवर्धनाय प्रौढप्रतापारुणलोचनाय नमोऽञ्जनानन्दकपीश्वराय कालाग्निदैत्यसंहर्ता सर्वशत्रुविनाशनः अचलोद्धारकश्चैव सर्वमङ्गलकीर्तिदः बलोत्कटो महाभीमः भैरवो मितविक्रमः तेजोनिधिः कविश्रेष्ठः सर्वारिष्टार्तिदुःखः उदधिक्रमणश्चैव लङ्कापुरविदाहकः सुभुजो द्विभुजो रुद्रः पूर्णप्रज्ञो नीलात्मजः राजवश्यकरश्चैव जनवश्यं तथैव च सर्ववश्यं सभावश्यं नमस्ते मारुतात्मजा महापराक्रमक्रान्तः
यक्षराक्षसमर्दनः सौमित्री प्राणदात्रा च सीताशोकविनाशनः रक्षोघ्नो जनाशूनुश्च केसरी प्रियनन्दनः सर्वार्थदायको वीरः मल्लवैरीविनाशनः सुमुखाय सुरेशाय शुभदाय शुभात्मने प्रभावाय शुभावाय नमस्ते मिततेजसे वायुजो वायुपुत्रस्य कपीन्द्रः पवनात्मजः वीरश्रेष्ठा महावीर शिवभद्र नमोऽस्तु ते भक्तप्रियाय वीराय वीरभद्राय ते नमः स्वभक्तजनपालाय भक्त्योद्यानविहारिणे दिव्यमालाशुभूषाय दिव्यगन्धानुलेपने सुप्रसन्नप्रसन्नाय सर्वसिद्धिप्रदो भव वातात्मजमिदं स्तोत्रं पवित्रं यः पठेन्नरः अचलां श्रियमाप्नोति पुत्रपौत्रादिवृद्धिदां धनधान्यासमृद्धिं च आरोग्यं पुष्टिवर्धनं बन्धमोक्षकरं शीघ्रं लभते वाञ्छितं फलं राज्यदं राजसम्मानं संग्रामे जयवर्धनं सुप्रसन्नो हनुमान् मे यशः श्रीजयकारकः श्रीहनुमान् महावीरो वीरभद्रवरोत्तमः वीरः शक्तिमतां श्रेष्ठो वीरेश्वरवरप्रदः यशस्करः प्रतापाढ्यो सर्वमङ्गलसिद्धिदः सानन्दमूर्तिर्गहनो गम्भीरः सुरपूजितः दिव्यकुण्डलभूषाय दिव्यालङ्कारशोभिने पीताम्बरधरप्राज्ञा नमस्ते ब्रह्मचारिणे कौपीनवसनाक्रान्ता दिव्ययज्ञोपवीतिने कुमाराय प्रसन्नाय नमस्ते मौञ्जीधारिणे सुभद्रशुभदाता च शुभगो रामसेवकः यशप्रदो महातेजा बलाढ्यो वायुनन्दनः जितेन्द्रियो महाबाहुर्वज्रदेहो नखायुधः सुराध्यक्षो महाधूर्यः पावनः पवनात्मजः वन्दमोक्षकरः शीघ्रः पर्वतोत्पाटनस्तथा दारिद्र्यभञ्जनः श्रेष्ठः सुखभोगप्रदायकः वायुजातो महातेजा सूर्यकोटिसमप्रभः सुप्रभादीप्तमद्भुता दिव्यतेजस्विने नमः अभयङ्करमुद्राय अवमृत्युविनाशिने संग्रामे जयदात्रे च अभिघ्नाय नमो नमः तत्त्वज्ञानामृतानन्द ब्रह्मज्ञो ज्ञानपारगः मेघनादप्रमोहाय हनुमद्ब्रह्मणे नमः रुच्चाड्यदीप्तबालार्क दिव्यरूपसुशोभितः प्रसन्नवदनश्रेष्ठा हनुमन्ते नमो नमः दुष्टग्रहविनाशश्च दैत्यदानवभञ्जनः साकन्यादिभूतहन्त्री नमोऽस्तु श्रीहनोमते महाधैर्य महाशौर्य महावीर महाबल अमेय विक्रमायैव हनुमन् वै नमोऽस्तु ते दशग्रीवकृतान्ताय रक्षः कुलविनाशिने ब्रह्मचर्यव्रतस्थाय महावीराय ते नमः भैरवाय महोग्राय भीमविक्रमणाय च सर्वज्वरविनाशाय कालरूपाय ते नमः सुभद्रदसुवर्णांग सुमङ्गलशुभङ्कर महाविक्रमसत्त्वाढ्य दिङ्मण्डलसुशोभिता पवित्राय कपीन्द्राय नमस्ते पापहारिणे
सुविद्यरामदूताय कपिवीराय ते नमः। तेजस्वी शत्रुहा वीरः वायुजः समप्रभावनः सुन्दरो बलवान् शान्तः आञ्जनेय नमोऽस्तु ते। रमानन्द जयकर जानकी स्वासद प्रभो विष्णु भक्त महाप्राज्ञ पिङ्गाक्ष विजयप्रदा राज्यप्रदः सुमाङ्गल्यः सुभगो बुद्धिवर्धनः सर्वसम्पत्तिदात्रे च दिव्यतेजस्विने नमः। कल्याणकीर्तये जयमङ्गलाय जगत्तृतीयं धवलीकृताय तेजस्विने दीप्तदिवाकराय नमोऽस्तु दीप्ताय हरिश्वाय महाप्रतापाय विवर्धनाय मनोजवायाद्भुतवर्धनाय प्रौढप्रतापारुणलोचनाय नमोऽञ्जनानन्दकपीश्वराय कालाग्निदैत्यसंहर्ता सर्वशत्रुविनाशनः अचलोद्धारकश्चैव सर्वमङ्गलकीर्तिदः बलोत्कटो महाभीमः भैरवो मितविक्रमः तेजोनिधिः कविश्रेष्ठः सर्वारिष्टार्तिदुःखः उदतिक्रमणश्चैव लङ्कापुरविदाहकः सुभुजो द्विभुजो रुद्रः पूर्णप्रज्ञो नीलात्मजः राजवश्यकरश्चैव जनवश्यं तथैव च सर्ववश्यं स्वभावश्यं नमस्ते मारुतात्मजा महापराक्रमक्रान्तः यक्षराक्षसमर्दनः सौमित्री प्राणदात्रा च सीताशोकविनाशनः रक्षोघ्नो जनाशूनुश्च केसरी प्रियनन्दनः सर्वार्थदायको वीरः मल्लवैरी विनाशनः सुमुखाय सुरेशाय सुभदाय शुभात्मने प्रभावाय सुभावाय नमस्ते मिततेजसे वायुजो वायुपुत्रस्य कपीन्द्रः पवनात्मजः वीरश्रेष्ठा महावीर शिवभद्र नमोऽस्तु ते भक्तप्रियाय वीराय वीरभद्राय ते नमः स्वभक्तजनपालाय भक्त्योद्यानविहारिणे दिव्यमालाशुभूषाय दिव्यगन्धानुलेपने सुप्रसन्नप्रसन्नाय सर्वसिद्धिप्रदो भव वातात्मजमिदं स्तोत्रं पवित्रं यः पठेन्नरः अचलां श्रियमाप्नोति पुत्रपौत्रादिवृद्धिदां धन्यधान्यासमृद्धिं च आरोग्यं पुष्टिवर्धनं वन्धमोक्षकरं शीघ्रं लभते वाञ्छितं फलं राज्यदं राजसम्मानं संग्रामे जयवर्धनं सुप्रसन्नो हनुमान् मे यशः श्रीजयकारकः।